प्रियांगो नमः शिवाय। वरदासुन्दरं मङ्गलकरं सर्वमङ्गलकर्यार्थे नमः शिवाय। पुत्रपुत्रिकाकर्यार्थे विद्यापरिपूर्णकर्यार्थे नमः शिवाय। दिवाकरसर्वमङ्गलकर्यार्थे नमः शिवाय। सर्वमङ्गलकर्यार्थे नमः शिवाय। मङ्गलकर्यार्थे नमः शिवाय। ओम प्रभु मृत्युंजय पराधुण महाप्रभु मङ्गलकर्यार्थे नमः शिवाय। सन्धिपिण्ड सदार्यकर्यार्थे नमः शिवाय। कष्टनिवार्थे व्याधिनिवार्थे नमः शिवाय। बोलिगणमङ्गलकर्यार्थे नमः शिवाय। जलकुण्ड सदार्यकर्थे प्रभु दीर्घाकर्यार्थे महाप्रभु नमः शिवाय। सकलमङ्गलदीर्घाकरन्त नमः शिवाय। प्रभु त्रिलोकनाथाय प्रभु मङ्गलकर्मकुण्ड सदार्यकरन्त महाप्रभु सदमनसिद्धमङ्गलकरन्त नमः शिवाय। जगज्जनाथाय नमः शिवाय। सकल व्याधिनिवारण कुरु मङ्गलकरेश्वर नमः शिवाय। नमः शिवाय। नमः शिवाय। सदापराध सर्वदुःखमोचनार्थे सर्वरोगव्याधिनिवार्थे नमः शिवाय। नागेश्वर चन्द्र सदाकरं नमः शिवाय। स्वयं प्रभु सर्वजन मङ्गलकरं नमः शिवाय। दुर्गापद मङ्गलकरं नमः शिवाय। सदापराधि प्रभु यज्ञमानि सुनील मङ्गलकरणिष्टगणानङ्गरं महाप्रभु सुनील मङ्गलकरं महाप्रभु सदापराध सर्वदुःखकरणानङ्गरं कोमेश्वर महेश्वर मङ्गलकरं महाप्रभु आकाशर मङ्गलकरणिष्टगणानङ्गरं अनुग्रहाकरं महाप्रभु सकल व्याधिमुक्तार्थे शिशिरजलदानविनियोगं नागेश्वरपुत्र श्रीमान प्रभु प्रभु परिपूर्णकरं नमः शिवाय। सकल पापरिष्टखण्डनार्थे नमः शिवाय। तल्लविद्यापरिपूर्णकरार्थे नमः शिवाय। सकल व्याधिमुक्तमङ्गलं नमः शिवाय। तल्लकनाथाय हेतृनयनं प्रभु मङ्गलकरं मङ्गलकरं सकल व्याधिमुक्तार्थे नमः शिवाय। शिशिरजलदानविनियोगं नमः शिवाय। भगवदमानकर मङ्गलकरं संसार सुखीकरं महाप्रभु नमः शिवाय। त्रिलोकनाथाय प्रभु मङ्गलाय नमः शिवाय। मृत्युंजय पराधखण्डनङ्गरं महाप्रभु सकल व्याधिमुक्तमङ्गलं महाप्रभु।